श्रीहनुमान् द्वादशनामावलिः ॐ श्री ओम हनुमते नमः ॐ अञ्जनीसुताय नमः ॐ वायुपुत्राय नमः ॐ महाबलाय नमः ॐ रामेष्ठाय नमः ॐ फाल्गुणसखाय नमः ॐ पिङ्गाक्षाय नमः ॐ अमितविक्रमाय नमः ॐ उदधिक्रमणाय नमः ॐ सीताशोकविनाशनाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ दशग्रीवस्य दर्पाय नमः ॐ श्रीहनुमते नमः ॐ अञ्जनीसुताय नमः ॐ वायुपुत्राय नमः ॐ महाबलाय नमः ॐ रामेष्ठाय नमः ॐ फाल्गुणसखाय नमः ॐ पिङ्गाक्षाय नमः ॐ अमितविक्रमाय नमः ॐ उदधिक्रमणाय नमः ॐ सीताशोकविनाशनाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ दशग्रीवस्य दर्पाय नमः ॐ श्रीहनुमते नमः ॐ मञ्जनीसुताय नमः ॐ वायुपुत्राय नमः ॐ महाबलाय नमः ॐ रामेष्ठाय नमः ॐ फाल्गुणसक्य नमः ॐ पिङ्गाक्षाय नमः ॐ अमितविक्रमाय नमः ॐ बुदधिक्रमणाय नमः ॐ सीताशोकविनाशनाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ दशग्रीवस्य दर्पाय नमः ॐ श्रीहनुमते नमः ॐ अञ्जनीसुताय नमः ॐ वायुपुत्राय नमः ॐ महाबलाय नमः ॐ रामेष्ठाय नमः ॐ फाल्गुणसखाय नमः ॐ पिङ्गाक्षाय नमः ॐ अमितविक्रमाय नमः ॐ उदधिक्रमणाय नमः ॐ सीताशोकविनाशनाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ दशग्रीवस्य दर्पाय नमः ॐ श्रीहनुमते नमः ॐ अञ्जनीसुताय नमः ॐ वायुपुत्राय नमः ॐ महाबलाय नमः ॐ रामेष्ठाय नमः ॐ फाल्गुणसखाय नमः ॐ पिङ्गाक्षाय नमः ॐ अमितविक्रमाय नमः ॐ उदधिक्रमणाय नमः ॐ सीताशोकविनाशनाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ दशग्रीवस्य दर्पाय नमः इति श्रीहनुमान् सम्पूर्णम्